नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मिडुष्टमाये च सुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च पृथ्व्याय च नमो आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः सूतस्याय च द्वीप्याय च ॐ आश्मा च मे मृत्तिका च मे गिरय च मे पर्वता च मे शिखता च मे वनस्पतय च मे हिरण्यं च मे यश्च मे शीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मा आपश्च मे वीरुदश्च मा ओषधयश्च मे कृष्टपच्चञ्च मे अकृष्टपच्चञ्च मे ग्राम्याश्च मे पशव अरण्याश्च यज्ञेन कल्पन्तां वित्यञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मा एमच्च मे इतिश्च मे गतिश्च मे इति पञ्चमोऽनुवाकः।